भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः। सञ्जय उवाच। तं तथा कृपयापेष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदन। श्रीभगवान् उवाच। कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लेप्यं मास्मगमः पार्थ नेतद्व्ययुपपद्यते। शूद्रं हृदय दौर्बल्यं त्यक्तवोत्तिष्ठ परन्तप। अर्जुन उवाच। कथं भीष्मम् अहं सङ्ख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके। हत्वार्थकामांस्तु गुरूनिहेव भुञ्ज्ये भोगान् रुधिरप्रदिग्धान्। न चेतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धृतराष्ट्राः। कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नं। न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमा वसपत्नमृत्यं राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच। एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्द मुक्त्वा तुष्टिं बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत। सैन्ययोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवान् उवाच। अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे। गतासु न गताश्वंश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिं धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ। सं दुःख सुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि द्रष्टुन्तस्तवनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं। विनाशम् अव्ययस्य न कश्चित् कर्तुमर्हति।
अन्तवन्त इमे देहा नित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। न एनं वेत्ति हन्तारं यश्चैनं मनयते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूय अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं य एनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शास्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः। अव्यक्त्योऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मनयसि मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्च चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यम् अवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याधियुद्धाच्छेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छयाच्चोपपन्नं स्वर्गद्वारमपाव्रतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गं
जित्वा वा भोक्ष्यसि महीं। तस्मादुत्तिष्ठ कौन्तेय, युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभो जयाजयो। ततो युद्धाय युज्यस्व, नैवं पापमवाप्स्यसि। एषा ते विहिता सांख्ये, बुद्धिर्योगे त्विमां शृणु। बुद्धया युक्तो यया पार्थ, कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति, प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य, त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिरेकः कुरु नन्दन। बहुशाखा हि अनन्ताश्च, बुद्धयो व्यवसायिनां। यामिमं पुष्पितं वाचं, प्रवदन्त्य विपश्चितः। वेदवादरताः पार्थ, नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपरा, जन्मकर्मफलप्रदां। क्रियाविशेषबहुलां, भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां, तया परतचेतसां। व्यवसायात्मिका बुद्धिः, समाधो न विधीयते। त्रैगुण्यविषया वेदा, निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थो, निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने, सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु, ब्राह्मणस्य विजानतः। कर्मण्यवाधिकारस्ते, मा फलेषु कदाचन। मा कर्मफलहेतुर्भुर्मा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि, सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्यसिद्धयोः समो भूत्वा, समत्वं योग उच्यते। दूरेण ह्यवरं कर्म, बुद्धियोगात् धनञ्जय। बुद्धौ शरणमन्विच्छ, कृपन्नाः फलहेतवः। बुद्धियुक्तो जहातीह, उभे सुकृतदुष्कृते। तस्मात् योगाय युज्यस्व, योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि, फलं त्यक्त्वा मनीषिणो। जन्मबन्धविनिर्मुक्ता, पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं, बुद्धिर्व्यतितरिष्यति। तदा गन्तासि निर्वेदं, श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते, यदा स्थास्यति निश्चला। समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच, स्थितप्रज्ञस्य का भाषा, समाधिशतस्य केशव। स्थितः धीः किं प्रभाषेत, किमासीत व्रजेत् किम्। श्रीभगवानुवाच, प्रजहाति यदा कामान्, सर्वान् पार्थ मनोगतान्। आत्मन्येवात्मना तुष्टः, स्थितप्रज्ञस्तदोच्यते। दुःखेषु अनुद्विग्नमनः, सुखेषु विगतस्पृहः। वीतरागभयक्रोधः, स्थितधीर्मुनिरुच्यते। यः सर्वत्रान्नभिस्नेहस्तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि,
तस्य प्रज्ञा प्रतिष्ठिता। यदा संहर्ते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततोऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्पर वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंस सङ्गस्तेषुपजायते सङ्गात् सञ्जायते काम कामात् क्रोधो विजायते क्रोधात् भवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवशेर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां मही चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमानम् अचलप्रतिष्ठं समुद्रमाप प्रविशन्ति तद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिपार्थ नैनं प्राप्य विभूयति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।